श्रीमद् वाल्मीकि रामायणं सुंदरकांडं सप्तमः सर्गः प्रसंगात् रावण भवनं तत्रस्थं पुष्पक विमानं च कवि वर्णयति सवेश्म जालं बलवान् ददर्श व्यासक्त वैदूर्य सुवर्ण जालं यथा महत् प्रावृषि मेघ जालं विद्युत्पिनद्धं सविहंग जालं निवेशनानं विविधाश्च शालाः प्रदान शंकायुध चापशालाः मनोहराश्चापि पुनर्विशाला ददर्श वेश्माद्रिषु चंद्रशालाः गृहाणि नानावसुराजितानि देवासुरैश्चापि सपूजिता सुपूजितानि सर्वैश्च दोषैः परिवर्जितानि कपीर्ददर्श स्वबलाञ्जितानि स्वबलार्जितानि तानि प्रयत्नाभिसमाहितानि मयेन साक्षादिव निर्मितानि महीतले सर्वगुणोत्तराणि ददर्श लङ्काधिपतेर्गृहाणि ततो ददर्शोच्छ्रित मेघरूपं मनोहरं काञ्चन चारुरूपं रक्षोधिपस्यात् बलानुरूपं गृहोत्तमं ह्यपति ह्यप्रतिरूपरूपम् महीतले स्वर्गमिव प्रकीर्णम् श्रिया ज्वलन्तं बहुरत्नकीर्णं नानातरूणां कुसुमावकीर्णं गिरेरिवाग्रं रजसावकीर्णं नारी प्रवेकौ कैरिव दीप्यमानं तटिद्भिरम्बोदर मर्च्यमानं हंस प्रवेकैरिव बाह्यमानं श्रियायुतं वेसुकृतं विमानं यथा नगाग्रं वसुधातु चित्रं तथा यथा नभश्च ग्रहचन्द्रचित्रं ददर्श युक्तीकृत चारुमेघ चित्रं विमानं बहुरत्नचित्रम् महीकृता पर्वतराजिपूर्णा शैलाः कृता वृक्षवितानपूर्णाः वृक्षाः कृता पुष्पवितानपूर्णाः पुष्पं कृतं केसरपत्रपूर्णं कृतानि वेश्मानि च पाण्डुराणि तथा सुपुष्पा अपि पुष्करिण्यः पुनश्च पद्मानि सकेसराणि वनानि चित्राणि सरोवराणि पुष्पाह्वयं नाम विराजमानं रत्नप्रभाभिश्च विगूर्णमानम् वेश्मोत्तमानामपि चोच्चमानं महाकपिस्तत्र महाविमानम् कृताश्च वैदूर्यमया विहङ्गा रूप्यप्रवालैश्च तथा विहङ्गाः चित्राश्च नानावसुभिर्भुजङ्गा जात्यानुरूपास्तुरगाः शुभाङ्गाः प्रवालजाम्बूनदपुष्पपक्षाः सलीलमावर्जितजिह्वपक्षाः कामस्य साक्षादिव भान्तिपक्षाः कृता विहङ्गाः सुमुखाः सुपक्षाः नियुज्यमानाश्च राजा गजाः सुहस्ताः सकेसराश्चोत्पलपत्रहस्ताः बभूव देवी च कृता सुहस्या सुहस्ता लक्ष्मीस्तथा पद्मिनी पद्महस्ता इतीव तद्गृहमभिगम्य शोभमानं सविस्मयो नगमिव चारुकन्दरम् इतीव तद्गृहमस् अभिगम्य शोभमाजम् सविस्मयो नगमिव चारुकन्दरम् पुनश्च तत्परमसुगन्धिसुन्दरम् हिमात्ययेन गमिव चारुकन्दरम् ततः स सीतां कपिरभि
पत्य पूजिताम चरण पुरीम दशमुखा बाहुपालिताम अदृश्यतम जनकसुताम सुपूजिताम सुदुखिताम परिगुण वेग निर्जिताम ततस्तदा बहुविध भावितात्मनः कृतात्मनो जनकसुताम सुवर्त सुवर्त्मनः अपश्यतो भव भवद अतिदुखितम मनः सचक्षुषः प्रविचरतो महात्मनः। इत्याश्रे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुंदरकांडे सप्तमः सर्गः।